श्री स्नेत श्रीसूर्यदेव अष्टोत्तरशतनामावळि ॐ अरुणाय नमः ॐ शरण्याय नमः ॐ करुणारससिन्धवे नमः ॐ असमानबलाय नमः ॐ हार्तरक्षकाय नमः ॐ आदित्याय नमः ॐ आदिभूताय नमः ॐ अखिलागमवेदिने नमः ॐ अच्युत्थाय नमः ॐ अखिलज्ञाय नमः ॐ अनन्ताय नमः ॐ इनाय नमः ॐ विश्वरूपाय नमः ॐ इज्जाय नमः ॐ इन्द्राय नमः ॐ भानवे नमः ॐ इन्दिरामन्दिराप्ताय नमः ॐ वन्दनीयाय नमः ॐ ईशाय नमः ॐ सुप्रसन्नाय नमः ॐ सुशीलाय नमः ॐ सुवर्षसे नमः ॐ वसुप्रधाय नमः ॐ वसवे नमः ॐ वासुदेवाय नमः ॐ उज्वलाय नमः ॐ उग्ररूपाय नमः ॐ होद्वघ्राय नमः ॐ विवस्वते नमः ॐ उद्

ऋषिवन्द्याय नमः ॐ ॐग्धन्ते नमः ॐ ऋक्षचक्रचराय नमः ॐ ॐजुस्वभावचित्ताय नमः ॐ नित्यस्तुत्याय नमः ॐ ऋकारमातृकावर्णरूपाय नमः तेजसे नमः ॐ ऋक्षादिनाथमित्राय नमः ॐ पुष्कराक्षाय नमः ॐ लुप् तदन्ताय नमः ॐ शान्ताय नमः ॐ कान्तिदाय नमः ॐ घनाय नमः ॐ कनत्कनकभूषाय नमः ॐ कद्योताय नमः ॐ लूताकिलधैत्याय नमः सत्यानन्दस्वरूपिणे नमः ॐ अपवर्गप्रदाय नमः ॐ हार्तशरण्याय नमः ॐ एकाकिने नमः ॐ भगवते नमः ॐ सृष्टिस्थि अत्यन्थकारिणे नमः ॐ गुणात्मने नमः ॐ घृणीधृते नमः ॐ बृहते नमः ॐ ब्रह्मणे नमः ॐ ऐश्वर नमः <गण्या> शर्वाय नमः ॐ हरिदश्वाय नमः ॐ शौरये नमः ॐ दशदीक्संप्रकाशाय नमः ॐ भ तवश्याय नमः ओजस्कराय नमः ॐ जैने नमः ॐ जगदानन्दहेतवे नमः ॐ जन्ममृत्युज्झराव्यावर्जिताय नमः स्थानसमारूढरतस्थाय नमः ॐ असुराराय नमः ॐ कमनीयकराय नमः ॐ अब्भवल्लभाय नमः ॐ अन्तब्रहीप्रकाशाय नमः ॐ अचिन्त्याय नमः ॐ आत्मरूपि ीणे नमः ॐ अच्युत्थाय नमः ॐ अमरेशाय नमः ॐ परज्योतिषे नमः ॐ अहस्कराय नमः ॐ रवहे नमः ॐ अरये नमः ॐ परमात्मने नमः ॐ तरुणाय नमः ॐ वरेण्याय नमः ॐ ग्रहणां पतये नमः ॐ भास्कराय नमः ओ आदिमध्यान्तरहिताय नमः ॐ सौख्यप्रदाय नमः ॐ सकलजगताम्पतये नमः ॐ सूर्याय नमः ॐ कवये नमः ॐ नारायणाय नमः ॐ परेशाय नमः ॐ तेजो य नमः ॐ श्रीं हिरण्यगर्भाय नमः ॐ क्रीं सम्पत् करायनमा हा ओम ऐं इष्टार्था धायनमा हा ओम हनुप्रसन्ना यनमा श्रीमते नमा हा श्रेयसे नमा हा ओम भक्तकोटि सौक्य प्रदायिने नमा हा ओम निकिलागमा वेद्या यनमा नि त्यानन्दाय नमः ॐ श्रीसूर्यनारायणाय नमः इति श्रीसूर्यदेव अष्टोत्तरशतनामावळि सम्पूर्णम् ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಅಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು